मुनित्रय प्रार्थना येनाक्षर समाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः येन धौता गिरः पुंसां विमलै शब्दवारिवे तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् ओम नमः पाणिनि कात्स्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। इन दिस क्लास वी विल कंटिन्यू दिस तच्छीलादि प्रत्यय प्रकरणम्। तच्छीलादि अर्थेषु प्रत्ययाः 171st रूल आद्रु गम हन जनह किकिनौ लिट्ट च छंदसि इति अनुवर्तते पूर्वसूत्रात्। संधि विभागं कुर्मः आद्रु गम हन जन आफ्टर दट पंचमी जन तेभ्य धातुभ्य इत्यर्थः। प्रत्ययौ की किन की एंड किन आर द प्रत्ययास हियर। लिट् च इत्युक्तम् की किन तयोः प्रयोगः लिट्टुवत् भवति इत्यर्थः। लिट्टुवत् लिट् लिट् मध्ये यानि कार्याणि भवन्ति द्वित्वादि कार्याणि तानि अपि की किन् इति प्रत्यययोगे भवन्ति इत्यर्थः। नौ हियर आत् दिस् वी शुड् नाट् टेक् इट् एस् तपरत्वम्। आत् द टकार इस् नाट् तपरत्वम्। It is only added here for uccharana saulabhyam, mukhasughardhaha. What is the danger if it is taken as taparam? Aath plus gam, aath plus ru iti vartate. After takara, paratvena rukaraha vartate. Taparaha, tasmat paraha, tatkalasya iti, taparas tatkalasya iti sutrena, तकारात् परं यः भवति तत्कालस्यैव ग्रहणं तस्य इति परिभाषा अस्ति। किन्तु अत्र तपरं नास्ति। अत्र दट् मीन्स् ऋकार वी शुड् नाट् टेक् तत्कालं। ऋकार हियर् इन् द सूत्र ऋकार इस् ह्रस्व। ओन्ली ह्रस्व ऋकार वी शुड् नाट् टेक्। वी केन् टेक् दीर्घ ऋकार आल्सो। दट् इस् वै It is said that takara is for mukha sulabhartha, uccharana solabhyartha, natu taparatvena iti. Now, what is the meaning of this sutra? Aath means aath plus ru. Akarantephyaha ityarthaha. Ru, ruvarnaha. गम हन जन इति धातवः। प्रत्ययौ की किन। हियर प्रत्यय वन प्रत्यय इज की अनदर इज किन। की मीन्स ककारः इत्तु भवति। एनी प्रत्यय एक्सेप्ट तद्धिता द फर्स्ट ककार विल बी द कित। सो की मध्ये इट इफ Kakara goes away as it is dropped, E will subsist. Kin, tatrapi nakaraha anti halaha, tasyapi ittvam bhavati. So here also, kakara if you take out, E will remain. So ki and kin both contain only E. The difference is swara, swara bhedaha. So, आकारान्तेभ्यः धातुभ्यः रुवर्णान्तेभ्यः
धातुभ्यः रुवर्णान्तेभ्यः इत्युक्ते वी कैन टेक् ह्रस्वकार एज वेल एज दीर्घकार. गम धातु घम धातोः हन धातोः जन धातोः तच्छीलादिषु अर्थेषु तच्छील तद्धर्म तत्साधुकारि इति अर्थेषु की किन् प्रत्ययौ भवतः तयोः कार्याणि लिट्वत् भवन्ति इत्यर्थः. नौ दीस् धातुस् आलरेडि वी आर् फेमिलियर् गम गम्लु गतौ हन हिंसागत्योः गम टु गो हन टु किल् टु डिस्ट्राय् जन जननि टु गिव् बर्त्. सो नौ लेट् अस् टेक् दि प्राक्टिकल् एक्साम्पल्स्. आकारान्तेभ्यः धातुभ्यः आकारान्तं विटेक् द धातु पा एण्ड् दा जस्ट् फार् एक्साम्पल् पा पानि आकारान्तः पा प्लस् की अदर्वैस् अथवा किन् बोत् कण्टेन् ओन्ली ई पा प्लस् ई. हियर् लिट्वत् कार्यं भवति लिट् मध्ये द्वित्वं भवति. सो पा गेट्स् रीडुप्लिकेटेड् पा पा प्लस् ई. अत्र प्रथम पा अभ्यासः अभ्यासस्य ह्रस्वः इति सूत्रेण तट् बिकम्स् पा. अङ्गस्य पा धातोः आतो लोपः इति सूत्रेण आकारस्य लोपः भवति. सो अङ्गे वाट् एवर् धातु इस् देर् पा आकारः लोपः भवति आकारस्य देन् इट् बिकम्स् प् ओन्लि पकार. सो अभ्यासः पा धातुः प् प्लस् इ पपिः इति रूपं भवति. पपिः सोमं सोमरसपानं तस्य स्वभावः इत्यर्थः. यज्ञेषु सोमरसपानं क्रियते यजमानैः ऋत्विभ्यः अपि. सोमरसपानं तस्य स्वभावः इत्यर्थे पपिः पपिः मीन्स् पानं तस्य स्वभावः इत्यर्थः. दा दुदाङ् दाने इति धातुः दा प्लस् की आर् किन् दा प्लस् इ लिट्वत् कार्यं द्वित्वं दा दा इ अभ्यासस्य ह्रस्वः द. अङ्गस्य आतो लोपः द द द प्लस् इ ददिः ददिः मीन्स् गा दातुं तस्य स्वभावः दानं तस्य स्वभावः इत्यर्थः. ददिः गाः इति वाक्योदाहरणं गाः मीन्स् कौस् द्वितीय गवां दानं तस्य स्वभावः इट् ईस् हिस् नेचुरल् बिहेवियर् टु गिव् कौस् इन् चारिटि इत्यर्थः. ऋकारान्तेभ्यः धातुभ्यः उदाहरणानि यु विल् टेक् ऋकारान्तधातुः तृ तृ तरण प्लवनयोः तरणं मीन्स् स्विमिङ्ग् प्लवनं फ्लोटिङ्ग् तृ प्लस् की आर् किन् तृ प्लस् इ द्वित्वं तृ तृ प्लस् इ अभ्यासस्य ऋकारस्य अकारो भवति उरत् इति सूत्रेण. सो तृ ऋकार गेट्स् अकार तस्मात् रपरं रपरत्वं. सो इट् बिकम्स् तर् अभ्यास बिकम्स् तर् धातुः तृ बिकास् दिस् इस् ए छन्दस्सूत्रं वी हव् टु फालो दि छन्दो ग्रामर् व्याकरणं यत् छन्दसि भवति तद् अत्र अनुसरणीयं. बहुलं छन्दसि इति सूत्रेण अत्र ऋवुकारस्य धातोः ऋकारस्य उकारः भवति देन् रपरत्वं भवत्येव. सो तृ बिकम्स् तुर्
अभ्यास बिकम्स तर एंड धातु बिकम्स तुर प्रत्यय ई सो हियर तर इति अभ्यास हलादिशेष रेफ लुप्यते ता विल रिमेन ततुर प्लस ई ततुरिहि इति रूपं भवति ततुरिहि इत्युक्ते तरणशीलः ए पर्सन हूज हैबिट हूज नेचर इज प्लवनम आर तरणम दट इज स्विमिंग आर फ्लोटिंग अनदर धातु विथ रूकारांतम गृ निगरणे निगरणम मीन्स जस्ट स्वैलोइंग टेकिंग इन द माउथ एंड स्वैलोइंग ग्रु ग्रु प्लस ई अभ्यास उरत् सो ऋका ऋकार गेट्स अकार विथ रपर सो गर् भवति देन अभ्यास कार्यम हलादिशेष ग शिष्यते कुहोश्चुहु इति सूत्रेण गकारस्य जकारो भवति सो ग्रु दि अभ्यास विल बिकम जा धातुः ग्रु प्लस ई पूर्ववत् बहुलं छन्दसि इति सूत्रेण ऋकारस्य उकारः रपरत्वं सो जगुर् प्लस ई जगुरिहि भवति जगुरिहि इत्युक्ते निगरणशीलः निगरणं तस्य स्वभावः इत्यर्थः नौ हैविंग फिनिश्ड ऋकारान्त धातु वी विल टेक अप गम धातुः गम गम गेट्स रिपीटेड गम गम प्लस ई गम अभ्यास दट बिकम्स मकार इज ड्रॉप्ड गकार गेट्स कन्वर्टेड टू जकार कुहोश्चुहु इति ज गम प्लस ई हियर गम हन जन घसाम उपधा लोपः निति अनंगि इति सूत्रेण अत्र गम धातोः किति परे वी आर नाउ अडॉप्टिंग की आर किन बोथ आर किट्स किति प्रत्यये परे गम धातोः उपधायाः लोपो भवति अत्र उपधा इस गकार अनंतरवर्ति अकार द अकार व्हिच फॉलोस गकार इज द उपधा हियर सो तस्य लोपः भवति सो गम बिकम्स गम जग्म जग्म प्लस ई जग्मिहि मीन्स गमनशीलः द नेचर इज गोइंग जग्मिर युवा इति वाक्यम युवा द यंग पर्सन हैज द नेचर ऑफ गोइंग ऑलवेज नेक्स्ट धातु इज हन हन हिंसा गच्छो हन टॉर्मेंटिंग और किलिंग हन गेट्स रीडुप्लिकेटेड हन हन प्लस प्रत्यय इज ई एज बिफोर हन नकारः लुप्यते हलादिशेषः हकारस्य जकारः कुहोश्चुहु इति ज हन बिकम्स ज अभ्यास धातु हन गमहन जन घसाम उपधालोपः इति सूत्रेण हकार अनंतरवर्ति अकारः तस्य लोपः भवति सो हन बिकम्स हन अत्र हो हन्तेर ग्निन्नेषु इति सूत्रेण अत्र हकारस्य घकारो भवति सो इट बिकम्स घ्न जघ्निहि इति रूपं जघ्निहि मीन्स हननशीलः हिज नेचर इज किलिंग जघ्निहि वृत्रम इति वाक्यम वृत्रासुरस्य हननमेव तस्य स्वभावः इट रेफर्स इंद्र द पुराण कथा अनदर धातु विल टेक नेक्स्ट जन धातु जन जनने टू गिव बर्थ जन गेट्स रीडुप्लिकेटेड जन जन प्लस ई अभ्यास हलादिशेष जा जा जन प्लस ई अत्रापि उपधालोपः हम गण गम हन जन घसाम उपधालोपः इति उपधालोपः सो अकार
जकार अनंतरवर्ती अकार लुप्यते सो इट बिकम्स ज ज प्लस न जकार नकार चुत्व संधिना किं भवति नकारस्य तवर्गस्य चवर्गो भवति नकारस्य न्यकारो भवति सो ज प्लस ज्ञ इट बिकम्स ज्ञ सो यज्ञ प्लस ई यज्ञि यज्ञि मीन्स जननशीलः द नेचर इज गिविंग बर्थ यज्ञिर् बीजम् इति वाक्यम् जनयितुं तस्य स्वभावः बीजस्य स्वभावः जनयितुं अत्र की एंड किन दीज आर द टू प्रत्ययस् एम्प्लॉयड हियर कित्वं गुणनिषेधाय वी विल टेक अप वन वार्तिकम रिलेटिंग टू दिस की एंड किन देर आर थ्री वार्तिकम्स फॉर दिस सूत्र द फर्स्ट वार्तिकम इज किकिनौ उत्सर्गः छन्दसि सदादिभ्यो दर्शनात् किकिनौ की इति तस्य प्रयोगः किन् इति तस्य प्रयोगः छन्दसि उत्सर्गः भवति इत्यर्थः उत्सर्ग मीन्स् सामान्य विधानम् अनन्तर प्रत्ययाः उत्सर्गस्य अपवादाः भवन्ति सो उत्सर्ग मीन्स् दि फस्ट् प्रत्यय इम्पोज्ड् इन् दोस् मीनिङ्ग्स् सो हियर् वाट् इस् दि पायिण्ट् इन् दिस् उत्सर्ग हियर् प्रकृतौ धातोः विद्यमानं विशेषं वर्जयित्वा केवलधातुमात्रादपि किकिनौ भवतः विदौट् हेविङ्ग् एनी रिगार्ड् फर् ए स्पेशल् मीनिङ्ग् आफ् दि धातु केवलधातुमात्रादपि एतौ द्वौ प्रत्ययौ की किन् इति प्रत्ययौ भवतः इत्यर्थे तर्हि वाट् इस् द रीज़न् फर् टेकिङ्ग् दिस् उत्सर्ग ओन्ली केवलधातुमात्रस्वीकरणस्य किं प्रयोजनम् इत्युक्ते कः हेतुः इत्युक्ते सदादिभ्यो दर्शनात् सदादिगणे एतेषां धातूनां दर्शनं भवति इति कृत्वा अत्र केवल सद् इत्यादि धातुमात्रप्रयोगे अपि किकिनौ भवतः अत्र उत्सर्गः कः उत्सर्गः अकारस्य एकहल् मध्ये अनादेशादेः लिट् इति सूत्रेण इन् लिट् प्रयोग वाट् हेपन्स् ईस् वेन् अकार इस् देर् बिट्वीन् टू सिङ्गल् हल्स् एकहल् मध्ये देर् आर् टू सिङ्गल् हल्स् वितौट् संयुक्ताक्षरं सिङ्गल् हल्स् इन् बिट्वीन् टू सिङ्गल् हल्स् देन् इस् वन् अकार देन् तस्मात् लिटि प्रत्यये एत्वं भवति अभ्यासलोपो भवति दट् मीन्स् सद फार् एक्साम्पल् इफ् यु टेक् सद धातुः सद सदृविशरणगति अवसादनेषु इति धात्वर्थः तस्मात् की आर् किन् सद् प्लस् की अत्र सकारः वर्तते दकारः वर्तते सिङ्गल् हल्स् अकार इस् देर् इन् बिट्वीन् अकार गेट्स् एकार अण्ड् अभ्यासस्य लोपो भवति सो सद् सद् प्लस् ई इति स्थिते सद् इत्यस्य अकारस्य एकारः अभ्यासस्य लोपः सेद् प्लस् ई भवति सेदिः इत्यर्थः सद विशरणगति अवसादनेषु अवसादनशीलः अथवा गमनशीलः इत्यर्थे भवति सेदी लैक्वैस् इन् सदादिगणे यद् धातवः वर्तन्ते वि विल् टेक् दि एक्साम्पल् आफ् अनदर् धातु नम प्रह्रस्वे शब्दे च धातु इस् नम् हियर् नम् नम् इस् बेण्डिङ्ग् डौन् आर् मेकिङ्ग् सौण्ड्स् तस्मात् की किन् प्रत्ययौ नम् गेट्स् रीडुप्लिकेटेड् नम् नम् प्लस् ई अभ्यासस्य लोपः अकारस्य एत्वं नम् बिकम्स् नेम्
the first num abhyasa gets dropped. So name plus e, namehi, namana shilaha ichartha. Namana means he has got the nature of bending down. Namaskara karanam, namehi. Another vartikam says, bhashayam dhain krui sru jeni gami namibhyaha. Kikinau vaktavyau. Here this is bhashayam sutram. Purva vartikam cha sutram cha chando visaye. Atra bhashayam api dhain krui sru jeni gami nami tebhyaha kikinau vaktavyau tachiladisu artheshu ichartha. Now in the main sutra we have taken akaranta dhatus. There we have not taken this dha as example. That could be taken. So not only in chandas but in lokabhasa also that gets kikin. Krui dhatuhu earlier we have not taken, that is additionally taken here. Sru dhatu also we have not taken, that is additionally taken here. Jana dhatu already taken. So jana. Gam is already taken. So jana gam and nam also, nam is taken in the vartikam, presently taken up. So here the new things are kri and sru. Let us take the prayogas one by one. Dha dhatuhu dudhai dharana poshanayoho iti sutram. Dharanam cha poshanam cha iti tasya arthaha. Litvat karyani bhavanti. Dha gets reduplicated. Dha dha ki or kin. I dha dha hi abhyasasya hraswaha. Dha becomes dha. Abhyase charcha iti sutrena jastvam. So dakaraha. Dha becomes dha abhyasa. Dhatuhu dha. Ato lopaha iticha iti sutrena akarasya lopaha. So the dh plus e dadhihi iti rupam. What does it mean? Dharanam asya svabhavaha iti. We have got a ikaranta napumsakalingam dadhi shabdaha. That means a curse. That is a slightly different. This is dadhihi asya svabhavaha dharanam saha ichartha. Krui dhatuhu. Kru plus kru plus e. Atra all the karyani will come, abhyasa karyani. Kakara becomes kru becomes kar. Urat iti sutrena. Haladi sesaha ka. Ka ichasya kuhos chuhu iti cha. So the abhyasa kru becomes cha. Kru plus e. Yanadeshaha. Kri bhavati. Chakrihi. Chakrihi means karanam tasya svabhavaha iti artha. Shru dhatuhu. Shru sarane. Shru shru plus e. Yathapurvam abhyasa karyani yanadeshaha. Sasrihi iti bhavati rupam. Saranam tasya svabhavaha ichyarthe. Sasrihi. Janadhatuhu. Janadhatuhu purvam svikrutam eva. Tad vede svikrutam. Idanim bhashayam api bhavati. Jan plus e jagnihi bhavati. Jagnihi. Jananam tasya svabhavaha. Gam dhatuhu. Tasyapi purve chandasi uktam. Idanim loka bhasancha, bhasayamcha. Gam plus e jagmihi. Gamanam asya svabhavaha icharthe. Nam, in the vartikam taken up just now, it has been taken.
सो नेमिहि अत्र अत एकहल्मध्ये एत्वं अभ्यासलोपश्च नेमिहि नमनमस्य स्वभावः पूर्वं वेदे उक्तं इदानीं लोकभाषायां च अनदर वार्तिकं इट इंक्लूड्स समदर धातुस विद यंग प्रत्ययः द वार्तिकं रीड्स एज अंडर सहि वहि चेलि पतिभ्यो यगंतेभ्यः किकिनौ वक्तव्यौ दिस की एंड किन प्रत्ययौ दिस आर टू बी एम्प्लॉयड ऑन सह धातुः वह धातुः चल धातुः पत धातुः आफ्टर एम्प्लॉयिंग यंग प्रत्ययः यंग प्रत्ययः पूर्वं इट हैज बीन एक्सप्लेन्ड दैट इज क्रियासमभिहारे यंग समभिहारः मीन्स क्रियायाः पौनःपुन्यं पुनःपुनःकरणं क्रियायाः एंड देन भुजं करणं अत्यधिकं करणं इच्छति अत्यधिकं करणं पुनःपुनःकरणं इच्छते धातोः यंग प्रत्ययो भवति सह धातोः यंग सह प्लस यंग प्लस तस्मात् किकिनौ ई सह प्लस या प्लस ई अत्र अभ्यासः भवति सह सह भवति अभ्यासे हलादिशेषः अत्र दीर्घो अकितः इति सूत्रेण अत्र अभ्यासस्य दीर्घो भवति अत्र सह इति हलादिशेषे किं भवति सा भवति तस्य दीर्घो भवति सो सा भवति धातोः सह प्लस यंग अत्र सह प्लस या इति स्थिते तस्मात् ई प्रत्ययः यंगो अचि इति सूत्रेण यंग यंग इत्यस्य यकारस्य अचि परे तस्य लोपो भवति सो हियर सह प्लस यंग प्लस ई सो आफ्टर यंग प्रत्ययः इकार इज देयर अच इज देयर सो यंग प्रत्यये यकारः लुप्यते सो सहय प्लस ई इति स्थिते सह प्लस ई शिष्यते अभ्यासः सा भवति सा सहिहि इत्यर्थे इति तस्य अर्थः सहनमश्च स्वभावः इत्यर्थे लाइकवाइज वह धातुः वह प्रापणे कैरिंग फॉरवर्ड वह वह प्लस यंग प्लस ई यथापूर्वं अभ्यासकार्याणि वह हकारः लुप्यते वा दीर्घो अकितः इति वा बिकम्स वा वह प्लस ई वा वह ई वा वहिः भवति वा वहिः इत्युक्ते वहनम् अस्य स्वभावः चल धातुः चल अस्माद् यंग एंड यंगंतेभ्यः की किन चल चल प्लस या प्लस ई यथापूर्वं चल इत्यस्य हलादिशेषः दीर्घो अकितः चल बिकम्स चा चल प्लस या प्लस ई इति स्थिते या इत्यस्य लोपः यंगु अचि इति सूत्रेण सो चेल प्लस ई चेली भवति चा चेलिहि इत्युक्ते चलनमस्य स्वभावः इति पत् धातुः पतुरु गतौ टु फॉल डाउन पतनं तस्य स्वभावः इत्यर्थे पत् पत् प्लस य भुशं पतनं तस्य स्वभावः अत्र यगंतं सो पुनः पुनः पतनं तस्य स्वभावः इतः पूर्वमपि पुनः पुनः सहनं पुनः पुनः वहनम् इति अस्माभिः यंग प्रत्ययस्य अर्थनिर्धारणं तत्र कर्तव्यं सो पुनः पुनः पतनं तस्य स्वभावः इत्यर्थे पत् पत् प्लस या प्लस की की आर् किन् ई पत् बिकम्स दीर्घो अकितः इति पा पा पत् प्लस ई पापतिः
अत्रापि यंग तस्य यंगो अचि इति यकारस्य लोपः पापतिः पुनः पुनः पतनम् अश्वभावः पूर्व प्रयोगेषु अपि पुनः पुनः सहनं तस्य स्वभावः पुनः पुनः वहनं तस्य स्वभावः पुनः पुनः चलनं तस्य स्वभावः इत्यादि नौ विल गो टू द नेक्स्ट सूत्र 172 स्वपि तृषोर् नजिंग नौ ही इज इंट्रोड्यूसिंग अनदर न्यू प्रत्यय नजिंग इति प्रत्यय स्वपि तृषोः दीज आर दि धातुस् स्वपि स्वपि धातोः तृष धातोश्च तच्छीलादिषु अर्थेषु कर्तृषु नजिंग प्रत्ययो भवति दिस् इज नॉट छंदसि इति निवृत्तम् सो लोकभाषायामेव एषः प्रयोगः स्वप् धातुः तृष धातुः प्रत्ययः नजिंग नजिंग मीन्स नकारः केवलं गुणप्रतिषेधार्थः अत्र अनुबन्धः दट इज गेट्स ड्रॉप्ड नजी अत्र इकारः उच्चारणार्थः सो नजिंग विल रिजल्ट इनटू नज्जि नौ स्वप् धातुः स्वप् धातोः अर्थः शये टु स्लीप स्वप् प्लस नज्जि स्वप् प्लस नज्जि इति स्थिते स्वप्नज्जि भवति स्वप्नज्जि इति पदस्य अन्ते चोः कुहु इति सूत्रेण जकारस्य गकारो भवति स्वप्नज्जि भवति वा अवसाने इति सूत्रे सूत्रेण चर्त्वमपि भवति विकल्पेन स्वप्नक् भवति स्वप्नक् अथवा स्वप्नग् स्वपनशीलः इत्यर्थः ए मैन हैबिचुएटेड टू स्लीप ऑफन तृष धातुः तृषा पिपासायां टू गेट थर्स्टी इत्यर्थः तृष धातोः तृष प्लस नजिंग तृष प्लस नज्जि तृष प्लस नज्जि तृष नज्जि भवति यथा पूर्वं तस्य चोह कुहु तृष्णग् भवति वा अवसाने इति तृष्णक् भवति तृष्णाशीलः इत्यर्थः तृष्णक् अत्र एकं वार्तिकं वर्तते अनदर धातु हैज बीन एडेड टू द लिस्ट दैट इज धृषेश्च इति वक्तव्यम् धृष धातोरपि अत्र नजिंग प्रत्यय विधाने योजनीयमिति वार्तिककारस्य अभिप्रायः धृष निधृषा प्रागल्भ्ये इति धातुः प्रागल्भ्यार्थकधातुः प्रागल्भ्यं नाम पाण्डित्यं पाण्डित्येन तस्य किञ्चित् अहङ्कारमपि तस्य तत्र सूच्यते प्रागल्भ्यार्थे प्रागल्भ्येन अहङ्कारप्राप्त्यर्थे धृष धातुः तस्मात् नज् प्रत्ययः तच्छीलादिषु अर्थेषु तृष् प्लस नज् इति स्थिते तृष्णज् भवति जकारस्य चोः कुः इति गकारः भवति वा अवसाने इति ककारः धृष्णक् अथवा धृष्णग् प्रगल्भशीलः इत्यर्थः नौ विल् गो टु द नेक्स्ट् सूत्र श्रू वन्द्योरारुः लोकभाषायां तच्छीलादिषु इति वर्तते अत्र ए न्यू प्रत्यय इज गेटिंग इंट्रोड्यूस्ड आरुः आरु इति प्रत्यय तच्छीलादिषु धातुः श्रू वन्द श्रू हिंसायाम् इति धातुः टॉर्मेंटिंग आर किलिंग वदि अभिवादन स्तुत्योः इति धातुः वदि इदितो नुम् धातोः इति अनेन वदि वन्द भवति सो श्रू धातुः वन्द धातुः ताभ्याम् आरु इति प्रत्ययो भवति तच्छीलादि तद्धर्म तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु
श्रू प्लस आरु श्रू गुण भवति इगंत गुण श्रू श्रू बिकम्स शर शर प्लस आरु शरारुहु हिंसनम तस्य स्वभाव जनरली इट इज यूज्ड फॉर मीनिंग एरो बाण अत्र इतः पूर्वं श्रुधातोः उकञ् प्रत्ययः अस्मिन्नेव अर्थेषु येषु एव अर्थेषु उत्पन्नः लष पद पद स्था भू वृष हन कम गम श्रूभ्यः उकञ् इति पूर्वसूत्रे उकञ् प्रत्यय विधान सूत्रे एतदुक्तं तत्र श्रू इति अपि योजितं दट मीन्स् तस्मात् उकञ् प्रत्ययोपि भवति येषु एव अर्थेषु सो तदपि भवति अत्र उकञ् प्रत्ययेन किं भवति श्रू प्लस् उक इति स्थिते शारुकः इति भवति उकञ् इति ञत्वा ञित् कारणत्वेन वृद्धिर्भवति श्रू बिकम्स् शार् शारुकः शारुकः मीन्स् आल्सो बाणः सो आरु प्रत्ययान्तेन शरारुः भवति उकञ् प्रत्ययान्तेन शारुकः भवति बोत् मीन् दि एरो वन्द् धातुः वन्द् तस्मात् आरु प्रत्ययः तच्छीलादिषु अर्थेषु वन्द् प्लस् आरु वन्दारु वन्दारु वन्दनं स्तुतिः तस्य शीलः इत्यर्थः वन्दारुः सामान्येन भक्तमुद्दिश्य उच्यते अत्रापि वन्द् धातुः अनुदात्तेत् अनुदात्तेत् च अकर्मकात् इति युचि प्रत्ययः उक्तः पूर्वं सूत्रेण अनुदात्तेस्तश्च अकर्मकात् युचि युचि प्राप्ते एतदपि भवति तदपि भवति युचि कृते वन्द् प्लस् युचि यु युवोरनाकौ अन वन्दनः वन्दनः वन्दारुः बोत् मीन् स्तुतिकारः स्तुति अच्च शीलः इति नौ विल् गो टु दि नेक्स्ट् सूत्रम् भियः क्रु क्लुकनौ तच्छीलादिषु इति अनुवर्तते क्रु क्लुकन् इति अत्र प्रत्ययद्वयं कृतं धातुः भियः भी इति शब्दस्य पञ्चमी एतत् इयङादेशः भियः भी भये इति धातोः च तच्छीलादिषु अर्थेषु क्रु क्लुकन् इति एतौ प्रत्ययौ भवतः क्रु लेट् अस् एक्सामिन् दिस् प्रत्यय ककारः इत् सो रु शिष्यते ओन्ली रु एतदपि कित् क्लुकन् अत्र ककारः इत् नकारोपि इत् हलञ्चम् इति सूत्रेण लुक इति दट् विल् रिमेन् इन् क्रु रु विल् रिमेन् क्लुकन् लुक विल् रिमेन् सो दीस् रु एण्ड् लुक आर् दि प्रत्ययास् टु बि एम्प्लाय्ड् आन् भी धातुः इन् तच्छीलादि अर्थेषु भी प्लस् रु भीरुः भीरुः इत्युक्ते भयशीलः कातरः कोवर्ड्ली नेचर् भी प्लस् लुक भीलुकः भयशीलः इत्येव अर्थः नौ दिस् इस् भीलुकः भीरुः भी धातोः अनदर् वार्तिकम् इस् देर् उत् सेस् क्लुकन् अपि वक्तव्यः इन् सूत्र क्लुकन् इति उक्तं पाणिनिका वार्तिककारः एड्स् क्लुकन् आल्सो क्लुकन् मीन्स् अत्र ककारः इत्त्वं भवति नकारः इत्त्वं भवति रुक पूर्वं क्लुकन् इत्यस्य लुक
अत्र कृकन् इत्यस्य रुक सो आन् भी धातुः कृकन् अपि भवति भी प्लस रुक अत्र कित्वात् कृकन् इत्यस्य कित्वात् भी इत्यस्य गुणः न भवति सो भी स्टैंड्स एज इट इज भीरुकः भीरुकः आल्सो मीन्स ए कोवर्ड भीरुः भीलुकः भीरुकः ऑल दिस थ्री दे मीन द सेम थिंग कोवर्डली नेचर नाउ वी विल गो टू द नेक्स्ट सूत्र स्थेष भास पिस कसो वरच तच्छीलादिषु नाउ द सूत्र इज इंट्रोड्यूसिंग अनदर न्यू प्रत्यय वरच स्थेष भास पिस कसौ स्था इति एकः धातुः ईश भास पिस कस तस्मात् पञ्चमी स्थेष भास पिस कस तस्मात् पञ्चमी कसः भवति एतेभ्यः धातुभ्यः वरच् प्रत्ययो भवति तच्छीलादिषु अर्थेषु वाट् आर् दिस् धातुस् हियर् स्था स्था गतिनिवृत्तौ टु स्टाण्ड् सस्पेण्डिङ्ग् दि मोशन् एण्ड् स्टाण्डिङ्ग् स्था ईश ईश मीन्स् ऐश्वर्ये लार्ड्शिप् भास दीप्त्यर्थकः भास दीप्तौ पिसृ गत्यर्थकः कस अपि गत्यर्थकः सो आफ्टर् दिस् धातुस् वरच् इस् दि प्रत्यय टु बि एम्प्लायिड् इन् दिस् तच्छीलादिषु अर्थेषु वरच् मीन्स् वर चकारः इत् भवति वर शिष्यते वी विल् टेक् अप् दि प्रयोगास् वन् बै वन् स्था स्था प्लस् वर स्थावरः स्थावरः मीन्स् स्थितिशीलः दे डोण्ट् मूव् बै नेचर् दे स्टाण्ड् बै नेचर् अन्मूविङ्ग् नेचर् स्थावरः प्रकृतौ स्थावराः वृक्षादयः पर्वतादयः ट्रीस् एण्ड् मौण्टेन्स् दे आर् काल्ड् स्थावर सृष्टि दि अदर् एनिमल् ह्यूमन् दे आर् काल्ड् जङ्गम स्थावरः ईश ऐश्वर्ये लार्ड्शिप् ईश प्लस् वर ईश्वरः ईश्वरः मीन्स् लार्ड् आफ् लार्ड्ली नेचर् भास दीप्तौ भास प्लस् वर भास्वरः दीप्तिशीलः दीप्तिशीलः विच् सैन्स् बै नेचर् पिसृगतौ पिस पिस् प्लस् वर अत्र लघूपधगुणः पि बिकम्स् पे पेस्वरः पेस्वरः मीन्स् गतिशीलः इत्यर्थः कसगतौ विपूर्वककस् स्वीकुर्मः विपूर्वककस् धातोः वरप्रत्ययः विकस्वरः विकसनशीलः इत्यर्थः सो दिस् स्थावर ईश्वर भास्वर पेस्वर विकस्वर ईस् आर् दि वर्ड्स् बिल्ट् बै वरच् प्रत्यय विल् गो टु दि नेक्स्ट् सूत्र यश्च यङः वरच् तच्छीलादिषु अनुवर्तते हियर् आल्सो वरच् प्रत्ययः बट् दिस् धातु इस् सेपरेट्लि मेन्शन्ड् हियर् बिकास् दिस् धातु वित् यङ् अन्तः वी हव् टु यूस् फर् वरच् प्रत्ययः सो यश्च मीन्स् या धातोः इत्यर्थः आतोलोपः इति आकारस्य लोपः भवति तस्मात् पञ्चमी यः भवति यः मीन्स् या प्रापणे इति धातोः इत्यर्थः दट् धातु आफ्टर् एम्प्लायिङ्ग् यङ् प्रत्ययः आन् दट् धातु तस्मात् वरच् प्रत्ययो भवति तच्छीलादिषु अर्थेषु सो या इस् दि धातु इस् टु बि टेकन् आफ्टर् विच् यङ् प्रत्ययः क्रियासमभिहारार्थे पौनःपुन्येन भुशम् इत्यर्थे या प्लस् यङ् द
That means he goes again and again. Ya plus yang. Yangi dvitvam bhavati. Ya plus ya. Ya plus ya plus ya. Atra tasmat varach pracheha. Ya plus ya. Ya plus ya plus vara. So here the abhyasa is ya, dhatu is ya, yakaro bhavati, ya varaha iti, bhusham gamanasilaha icharthe, ya varaha. Ya means to go. Bhusham gachati, bhusham gamanameva tasya svabhavaha icharthe, ya varach prachayantena, ya varaha iti shabdaha bhavati. Dirgho akitaha iti atrai, ya ichasya atra ya abhyasasya hraswaha bhavati, generally. But here, because this is akit prachayaha, dirgho akitaha iti abhyasasya dirghaha bhavati, ya varaha iti. Now we will take up another sutra. Another sutra, the other sutra is introducing a new pracheya, quip. Braja, bhasa, dhurvi, dyuta, urji, pru, ju, gravastuvaha, quip, tachiladishu ardheshu. Here, we have got the dhatus braji, bhasa, dhurvi, dyuta, urji, pru, ju, stu dhatu. That stu dhatu along with one upapadam, grava. Grava purvaka stu dhatu. Ete bhya dhatu bhya tachila adishu ardheshu viprachayo bhavati. Now let us examine this nature of this prachaya. Quip. Atra. Kakaraha, pakaraha, itau bhavataha. Kakaraha, lashakvatadhite iti sutrena, pakaraha, halancham iti sutrena, atra visishyate, verapruktasya iti sutrena, tasya api lopo bhavati. So, this kviprachaya, sarvalopi prachayaha, nothing subsists. Brajadibhyaha dhatubhyaha, tachiladishu ardheshu kartrushu viprachayo bhavati. Let us examine the prayogas one by one. Braja deeptav, to shine. Brajate. Braja plus quip. Quip sarval opi. So braji is the shabda. Vipurvaka braji, vibraji bhavati. Atra one special karyam comes here. Braji dhatuhu, jakaranta dhatuhu, vrascha bhrascha sruja mruja braja chasam saha iti sutrena, atra padante jakarasya sakaro bhavati. So it becomes a vibhrash. Padantasya sakarasya jastom api bhavati. So, ja, vibhraji. So, vibhraji becomes vibhrash. Then, vibhrash becomes vibhrad. Jastom, dakaraha. Va avasane isti takaraha. Vibhrat. So, vibhraji becomes vibhrash. And then, vibhrad. Vibhrat also. Vibhrat iti final rupam. Vibhrat means visheshena deepyate, visheshena bhrajate ichartha. Vibhrat iti prathama vibhakti ekavachanam. Vibhrat, vibhrajau, vibhrajaha. Vibhrat means deeptisilaha, who shines by nature. Bhasru deeptav. Both are braj and bras, same meaning,
but rupa is different. Bhasru deeptau, bhas, bhas plus kvip pracheha, kvip sarvalopi, bhas, bhas prathama vibhakti ekavachane sakara shrutvam bhavati visargo bhavati bhaha, bhaha bhasau bhasaha, trini rupani prathama vibhaktau. So this is deeptisilaha itcheva arthaha. Durvi himsarthaha. Durvi dhatuhu himsarthaha. Durva plus kvip. Durva, kvip sarvalopi. Atra ral lopaha iti sutrena rakarat vakarasya lopo bhavati. So it becomes dur. Again, this becomes refanta dhatuhu. Ruvor upadhayaha dirgha ikaha iti sutrena. Refantasya dhatoho purvasya ikaha dirgho bhavati. Ukarasya ukaro bhavati. Dhur becomes dhur. So dhur ityasya prathama vibhaktau dhuhu rutvasya visargaha. Dhuhu iti rupam bhavati. Dhuhu dhurau dhuraha. Iti a person who has got the nature of shaking or trembling or agitational nature. And then we will take the next dhatu, dhyuta, along with one upasarga purvakam. Vipurvaka dhyuta dhiptav. Viseshena jyotate ichartha. Viseshena bhasate ichartha. It shines specially. Viseshena adhikena ichartha. Vipurvaka dhyuta dhiptav dhatoho. Vidhyuta tasmat kvip. Sarvalopi. Vidyut bhavati. Vidyut iti takaranta shabdaha. Vidyut vidyutau vidyutaha. Viseshena dhyotanam tasya svabhavaha. Generally this word is used for expressing lightning. Or you may say thunderbolt also. Heavy rains, lightning and thunderbolts. Urja balaprapanayoho iti dhatupataha. Shakyardhaha. Urji tasmat kvip. So kvip sarvalopi urji. Choho kuhu padante. Iti atra jakarasya kakaro bhavati. Urji. Urk bhavati. Va avasa. Gakaro bhavati. Gakarasya va avasana iti kakaraha. Urk iti prathama vibhakti ekavachana rupam. Urk urjau urjaha. Urk means shakti ichardhaha. Pru palana purana yoho. Tasmat kviprachayaha. Pru plus kvip. Kvip sarvalopi. Pru bhavati. Udu osthya purvasya iti sutrena. This is rukaraha pakarasya pakaram purvam vartate. Osthya, osthya varnaha. Purvam vartate iti ostya purvasya rukarasya ukaro bhavati iti sutrena atra rukarasya ukaro bhavati. So it becomes raparatvena ur bhavati. Pru becomes pur. Pur atra pur plus prathama vibhaktau kim bhavati ruo rupadhayaha dirghaha ikaha iti sutrena pur iti refanta धातु हुई थी कृत्वा अत्र उकारस्य दीर्घो भवति पूर भवति. सो प्रथमा विभक्ति एकवचने पूहु पुरौ पुरः पालनशीलः इत्यर्थः. अत्रापि एकं वार्तिकं वर्तते. वार्तिकं इज एडिंग अनदर धातु विद सम स्पेशल कार्यम आल्सो. जवतेः दीर्घश्च निपात्यते. जवतेर धातो हो जु इति सौत्रो धातु हो वेग गमनम इच्छर्था. जवते हे धातो हो दीर्घः अपि निपात्यते. जुरु प्लस क्विप नॉट जुरु. जवते हे धातो हो जु जु इति धातु हो जु प्लस क्विप. सो इट बिकम्स जु ओनली. क्विप इज सरल ओपी. दीर्घत्वम निपात्यते. सो जू बिकम्स जू
सो तस्मात् प्रथमा विभक्ति एकवचन जूह जुवौ जुवः इति त्रीणि रूपाणि भवन्ति वेगगमनशीलः इत्यर्थः अनंतर धातुः ग्रावपूर्वक स्तु धातुः स्तु स्तुतौ ग्रावः मीन्स पाषाणम् आर ए पर्वतः ग्रावपूर्वक स्तु ग्रावन इति नकारांत शब्दः ग्राव प्लस स्तु इति स्थिते अत्र नलोप प्रातिपदिकांतस्य इति ग्रावस्तु भवति ग्रावपूर्वक स्तु धातोः ग्रावस्तु प्लस क्विप् क्विप् इत्यस्य सर्वलोप स्वरलोपत्वं ग्रावस्तु भवति क्विप् इति पित् इति कृत्वा ह्रस्वस्य पिति कृति तुक् इति सूत्रेण तुगागमो भवति सो आफ्टर स्तु विल गेट तकार ग्रावस्तुत् ग्रावस्तुत् इति रूपं ग्रावस्तुत् एकवचनं ग्रावस्तुतौ ग्रावस्तुतः व्हाट इज द मीनिंग ऑफ दिस ग्रावस्तुत् ग्रावन ग्राव इति पाषाणार्थः पाषाणं स्तौति पाषाणस्तवनमेव तस्य स्वभावः हि हैज गॉट द नेचर ऑफ प्रेइंग रॉक्स प्रेइंग माउंटेन्स आर प्रेइंग क्लाउड्स ए पर्सन हु डज दिस प्रेइंग एक्शंस नेचुरली आर एब्ली इत्यर्थे ग्रावस्तुत् इति शब्दः भवति सो विद दिस सूत्र वी विल कम टू अवर एंड ऑफ द लेसन विथ शांति मंत्र ॐ सहनावतु सहनौ भुनक्तु सह वीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विस्मिदाविषावहै ॐ शांति शांति शांति।